इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः परमानन्द झा प्रथमम् मुख्य वार्ताः प्रधानमन्त्री श्री नरेन्द्र मोदी गतसायं अमृतसरे जलियावाला बाग स्मारकस्य पुनर्नवीकृतं परिसरं राष्ट्राय समर्पितवान् राष्ट्रव्यापि कोविड रोधी मसूरणाभियानस्य अन्तर्गतं देशे अद्यावधि मसूरितानां जनानां संख्या 63 कोटिम् अतिक्रांता अमेरिकीयो राष्ट्रपतिः जो बाइडन नातिचिरमेव काबुल विमान पत्तने अपरस्यापि आतंकवाद्याक्रमणस्य प्रबल संभावनां व्यक्तीकृतवान् अपि च टोक्यो ओलंपिक क्रीडासु दिव्यांगजनेभ्यः अनुवर्तमाने द्वन्द्वे भारतस्य भाविना पटेलः टेबल टेनिस क्रीडा स्पर्धा श्रृंखलायाः निर्णायक चक्रे अद्य प्रातः अचिरमेव चीनदेशीयां प्रतिद्वन्द्विनीं यिंग हुम सम्मुखीकरिष्यति प्रियाः श्रोतारः देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम् भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणम् अवश्यं स्वीकुर्वन्तु असावधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु मुखावरणं धारयन्तु सामाजिक दूरतां पालयन्तु पाणिपादं च यथासमयं क्षालयन्तु औषधम् अपि सावधानता अपि इदानीं वार्ताः विस्तरेण प्रधानमन्त्री श्री नरेन्द्र मोदी गतसायं अमृतसरे जलियावाला बाग स्मारकस्य पुनर्नवीकृतं परिसरं राष्ट्राय समर्पितवान् सः अवसरेऽस्मिन् तत्रैव सद्यो निर्मिताः संग्रहालय वीथीः अपि दृश्य श्रव्य प्रणाल्या समुद्घाटितवान् एतदवसरे पंजाबस्य पावनीं भूमिं प्रणमन् प्रधानमन्त्री ऐतिहासिके दारुणतमे जालियावाला बाग कांडे प्राणाहुतिं प्रदत्तवद्भ्यो बलिदानिभ्यः श्रद्धांजलिं समार्पयत् श्रीमोदी अवदत् यत् जलियावाला बाग स्थलम् अगणितान् क्रान्तिकारी वीरान् स्वाधीनता प्राप्तये साहसाश्रयणाय प्रेरितवत् राष्ट्रव्यापि कोविड रोधी मसूरणाभियानस्य अन्तर्गतं देशे अद्यावधि मसूरितानां जनानां संख्या सम्प्रति 63 कोटिम् अतिक्रान्तास्ति गृहमन्त्रालयः अवदत् यत् केरल प्रभृतीनि कतिपय क्षेत्राणि परित्यज्य सम्पूर्णे देशे सम्प्रति कोविड संक्रमणं सुतरां नियन्त्रणाधीनं दृश्यते फिट इण्डिया इत्यभियानस्य द्वितीय वर्षपूर्तिम् उपलक्ष्य स्वाधीनतायाः अमृत महोत्सवस्य अंगत्वेन च अद्य फिट इण्डिया इति नाम्नो दूरभाष तन्त्रांशस्य शुभारम्भं विधास्यति कार्यक्रमोऽयम् अद्य दिल्ल्याः मेजर ध्यानचन्द राष्ट्रिय क्रीडांगणे सम्पत्स्यते प्रधानमन्त्री श्रीनरेन्द्र मोदी आकाशवाण्याः मन की बात इति धारावाहिक कार्यक्रमस्य 80तमे अंके अद्य पूर्वाह्णे 11 वादने पुनरेकवारं देश विदेशस्थेभ्यो जनेभ्यः स्वविचारान् प्रकाशयिष्यति अस्य कार्यक्रमस्य साक्षात् प्रसारणम् आकाशवाणी दूरदर्शनयोः सकलाभ्योऽपि प्रवाहिकाभ्यः विधास्यते अमेरिकीयो राष्ट्रपतिः जो बाइडन नातिचिरमेव काबुल विमान पत्तने अपरस्यापि कस्यचन आतंकवाद्याक्रमणस्य प्रबल संभावनां प्रकाशितवान् तेनोक्तं यत् तत्र स्थितिः अतितरां संकटापन्ना विद्यते गत गुरुवासरे तत्र आतंकवादिभिः दुरापादितेष् भीषणेष् आत्मघात्याक्रमणेष् पादोन 200 प्रायाः जनाः मृत्युमुपगताः आसन् टोक्यो नगरे दिव्यांगजनेभ्यः अनुवर्तमानासु ओलंपिक क्रीडासु भारतस्य भाविना पटेलः टेबल टेनिस क्रीडा स्पर्धा श्रृंखलायाः निर्णायके चक्रे अद्य प्रातः अचिरमेव चीनदेशीयां प्रतिद्वन्द्विनीं यिंग हुम सम्मुखीकरिष्यति तया गतसायं उपान्त्यचक्रे चीनदेशमेव पराजित्य निर्णायके चक्रे प्रवेशो लब्धः इति वार्ताः